માં છે. મસ્તાની સર્વભૂતાની ન ચાહમ તેષવસ્થિતા ન ચ મસ્તાની ભૂતાની પશ્ય મે યોગમૈશ્વરમ ભૂતભૃન્ન ચ ભૂતસ્થો મમાત્મા ભૂતભાવના યથા આકાશ સ્થિતો નિત્યમ વાયુઃ સર્વત્ર ગો મહાન તથા સર્વાણી ભૂતાની મસ્થાની અતિબધારય સર્વભૂતાની કૌંતેય પ્રકૃતિમ યાન્તિ મામિકમ કલ્પક્ષયે પુનસ્તાની કલ્પાદો વિસૃજામ્યહમ પ્રકૃતિમ સ્વામદવષ્ટભ્ય વિસૃજામિ પુનઃ પુનઃ ભૂતગ્રામમિમં કૃષ્ણમ અવશમ પ્રકૃતેર્વશાત ન ચ મામ તાની કર્માણિ નિબધ્નન્તિ ધનંજય વદાસીનમ અસક્તમ તેષુ કર્મસુ મયાધ્યક્ષેન પ્રકૃતિમ સૂયતે સચરાચરમ હેતુનાનેન કૌંતેય જગદ વિપરિવર્તતે અવજાનાતિ મામૂઢા માનુષીમ તનુમાશ્રિતા પરમ ભાવમજાનંતો મમ ભૂત મહેશ્વરમ મોઘાશા મોઘ કર્માણો મોઘ જ્ઞાન વિચેતસ રાક્ષસીમ આસુરીમ ચૈવ પ્રકૃતિમ મોહિનીમ શ્રિતા મહાત્માનસ્તુ મામ પાર્થ દૈવીમ પ્રકૃતિમાશ્રિતા ભજન્તે અનન્ય મનસો જ્ઞાત્વા ભૂતાદિમ અવ્યયમ. ચેપ્ટર 9 વર્સ નંબર 13. સતતમ કીર્તયંતો મામ યતંતશ્ચ દૃઢવ્રતા નમસ્યંતશ્ચ મામ ભક્ત્યા નિત્યયુક્તા ઉપાસતે. 15 નંબર. જ્ઞાનયજ્ઞેન ચાપ્યન્ને યજંતો મામ ઉપાસ્યતે એકત્વેન પૃથક્ત્વેન બહુધા વિશ્વતો મુખમ અહમ ક્રતુરહમ યજ્ઞ સ્વદાહમહમ ઔષધમ મંત્રોહમામ એવાજ્ય અહમ અગ્નિરહમ હુતમ પિતાહમસ્ય જગત માતા ધાતા પિતામહ વેદ્યમ પવિત્રમ ઓમકાર વૃક્ષામયજુરેવ ચ ગતિભર્તા પ્રભુ સાક્ષી નિવાસ ક્ષણમ શ્રુહુત પ્રભવ પ્રલયસ્થાનમ નિદાનમ બીજમવ્યયમ તપામ્યહમહમ વર્ષમ નિગૃણામ્યુત્સૃજામ્ય ચ અમૃતંશ્ચૈવ મૃત્યુશ્ચ સદા સચ્ચાહમર્જુન त्रैविध्यमां सोमपापूत पापा यज्ञैरिष्ट्वा सर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति निव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्ना गतं गतं काम लभन्ते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् यप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानाति तत्त्वेनातश्रवन्ति ते यान्ति देवान् व्रता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपरहतम् अश्नामि प्रयतात्मना यत्करोषि यद् अश्नासि यज्जुहोसि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रिय ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजन्ते मामनन्यभाक् साधुरेव स मंतव्य सम्यक व्यवसितो हि स क्षिप्रं भवति धर्मात्मा शाश्वत शांतिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति मां हि प्रार्थ विपाश्रित्य ते येऽप्यस्यु पापयोनय स्त्रियो वैश्यस्तथा शूद्रस् तेऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्य भक्ता राजश्रेयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजीमां नमस्कुरु मामे वैश्यसि विक्तेवम् आत्मानं मत्परायणम्. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योग नाम 9मो अध्यायः. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. अथ 10मो अध्यायः विभूति योगः. भूय एव श्री भगवान उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवं न महर्षय
अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमदादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापे प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमा शमा सुखं दुःखं भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधा महर्षयः सप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्विता मच्चित्ता मद्गता प्राण बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजन्तमः नाशयामि आत्मभावस्थो ज्ञानदीपेन भास्वता परं ब्रह्म परम् अर्जुन उवाच परं ब्रह्म परं धामं पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिनारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे स्वयमेतद्धृतं मन्ये यन्मां वदसि केशव नैते भगवन् व्यक्तिं विदुर्देवानदानवः स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुं हर्हसि शेषेण दिव्या ह्यात्मविभूतया याभिर्विभूतिभिर्लोकान् इमां साम्बाप्य तिष्ठसि कथं विद्यामहं योगिं सां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मतं हन्तते श्रीभगवान् उवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतया प्राधान्यतः कुरु श्रेष्ठ नासन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादित्यमध्यश्च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविमर्षुमां मरीचिर्मरुतामस्मि नक्षत्राणामहं सचिम् वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षराक्षसां वशूनां पावकाश्चास्मि मेरुशिखरिणामहं पुरोधसांश्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनाहं स्कन्दं सरसामस्मि सागरः महर्षीणां भृगुरहं गिरिरामस्मेकम् अक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनिः उच्छ्रेश्रवासो अश्वानां विद्धि माममुत्रोद्भवम् ऐरावतं गजरान्द्राणां नराणां च नराधिपम् आयुधानां वज्रम् अहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणाम् आर्यमाश्चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभूतामहं चषाणां मकरश्चास्मि श्रोतमास्मस्मि जाह्नवी सर्गाणां मन्दिरादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वसमाकिसि कस्य च अहमेवाक्षयकालो धाताहं विश्वतोमुख मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीवाक्च नारीणां स्मृतिमेधा धृतिक्षमा बृहत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुशमाकरः द्युतं छलयतामस्मि तेजस्तेजस्विनामहं यशोऽस्मि व्यवसायोऽस्मि
सत्वं सत्त्ववताहमं कृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जय मुनीनां पाप्यहं व्यासं कवीनामुशनः कवि दण्डोदमयतामस्मि नीतिरश्मि जिगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यञ्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचर नान्तो नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु तद्देशत प्रोक्त विभूते विस्तरो मया यद्यद्विभूतिमस्तत्त्वं श्रीमदूर्जितमेव तत्तदेवावगच्छत्वं मम तेजो ससम्भव अथवा बहुनेतेन किज्ञातेन तवार्जुन विष्टभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोग नाम 10मोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। यस यस माताजी 12th चैप्टर तमे रिसाइट करी शकशो। थैंक यू। हरि बोल। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। मदनुग्रहाय परमं गुह्यम् आध्यात्मसंज्ञितं यत्ययोक्तवचस्तेन मोहोऽयं विगतो मया भवाप्ययो हि भूतानां श्रुतो विस्तरशो मया तत्त्वतः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वरम् द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयामात्मनमव्ययं पश्य मे पार्थरूपाणि शतशोऽथ सहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मारुतस्तथा बहूनि अदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहेकस्तं जगत्कृत्स्नं पश्चादश्चराचरं मम देशे गुडाकेश यच्चन्न द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव सचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम् एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यथायुधं दिव्यमाल्यम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयदेवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रास्त भवेद्य उदपस्थिता यदि भासदृशी स्यात् भासस्तस्य महात्मना तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जय प्रणम्य शीर्षा देवं कृताञ्जलिरभाषत पश्यामि देवांस्तव देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं मृषींश्च सर्वानरुङ्गाश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि देव विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमनन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कादतिमप्रमेयं तमक्षरं परमं वेदितव्यं तमक्षरं विश्वस्य परं निधानं त्वमव्ययं शाश्वतधर्मगोप्ता सनातनं स्वं पुरुषो मतो मे अनादिमध्यमनन्तवीर्यम् अनन्तबाहु शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावात् पृथिव्योदरमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वात् अद्भुतस्वरूपं त्वमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सूरसङ्घा विशन्ति केचिद्विता प्राञ्जलयो गृह्णन्ति स्वस्तिक्त्वा महर्षिसिद्धसङ्घा
स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतश्चोमपाश्च गन्धर्वे अक्षाराशुरसिद्धसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदरं बहुद्रंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तहताहं नभस्पृशं दीप्तम् अनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हितां प्रव्यथितान्तरात्मा त्रुतिं न वन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्रेव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमीचिता च त्वां धृतराष्ट्रस्य पुत्रा सर्वे सवेहावनिपालसङ्गे भीष्मो द्रोणप्रसुतपुत्रस्तथासो सहास्मदीरेरपि योधमुख्ये वक्त्राणि ते त्वर्माणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितेरुत्तमाङ्गैः यदा यथा नदीनां बहुवोऽम्बुवेगा विभिमुखा धवन्ति तथा तवापि नवलोकवीरां विशन्ति वक्त्राण्यभिज्वलन्ति तथा प्रदीप्तं जलं प्रतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकात् स्तवापि वक्त्राणि समुद्धवेगा लेलीहसे ग्रसमानः समन्तात् लोकान् समाग्रान् वदनेर्जलब्धि तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रः प्रतपन्ति विष्णु आख्य हिमेको भवनाग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वा न भविष्यन्ति सर्वे येव स्थिता प्रत्यनिकेषु योधा तस्मात्मुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समग्रं मयैवेते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिम् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरां मया हतां संजय मामवतिष्ठा युद्धस्य जेतासि रणे सपत्नान् एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्कृत्वा भूयैवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृच्छेत् अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा कस्माच्च तेन नमरेन्महात्मन् गरीयसे ब्राह्मणोऽप्याधिकरते अनन्तदेवेश जगन्निवास तमक्षरं सदसत्तत्परं यत् तमादिदेव पुरुषपुराण तमस्य विश्वस्य परं निधानं वेतासि वेद्यं च परं च धामं त्वया त्वतं विश्वमनन्तरूपं वायुर्यमोऽग्निर्वरुणः प्रजापतिस्त्वं प्रपितामहस्तं नमो नमस्ते तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामतविभ्रमस्त सर्वं समाप्नोति स ततोऽसि सर्वं सखेति मत्वा प्रसभं ययुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया तत् प्रमादात् प्रणयेन वापि यञ्चावः सार्थमसत्कृतोऽसि विहारशय्यासन भोजने एको अथवाप्युचत तत्समक्षं तक्षामये त्वामहमप्रमेय पितासि लोकस्य चराचरस्य तमस्य पूज्यस्य गुरुर्गरीयान् न तत्समोऽप्यधिति कर्तृकुतोऽन्य लोकस्त्रये अप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वमहम् ईशमीड्यं पितेव पुत्रेस्य सखेव सख्यु पियः प्रियायासि देह सोढुं એને કે ને બંધ કરવા બાજુ अदृष्टपूर्वं रसितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे देवरूपं प्रसीद देवेश जगन्निवास
किरीटिनं गदिनं चक्रहस्तं मिच्छामि त्वां द्रष्टुमिह तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मेन त्वदेन्येन दृष्टपूर्वं न वेदज्ञानेन धनेन दाने न च क्रियाभिर्न तपोभिरुग्रे एवं रूपं शक्यमहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मां च विमूढभावो दृष्ट्वा रूपं घोरम् इद्रुममेदं व्यपेतभिप्रीतमाना पुनस्त्वात् तदेव मे रूपमिदं प्रपश्य इत्यर्जुनं वासुदेव तथक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासमास भूय भीतमेन भूत्वा पुनः सौम्यवपुर्महात्मा द्रष्टवेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्त संवेद सचेता प्रकृतिं गतः सुदर्शनम् इदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यदर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्या शक्त अहमेवां विदो जना ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्त संगवर्जित निर्वैरः सर्वभूतेषु य स मामेति पाण्डव ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विश्वदर्शनयोग नाम एकादशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा ख्याति माता जी हरे कृष्णा माता जी चैप्टर 12 भक्ति योग श्री अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चापि अक्षरमव्यक्तं तेषां के योगवित्तमाः श्री भगवान उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तत मामिच्छाप्तुं धनञ्जय अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तथा कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्याग त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोर्बुद्धिः यो मद्भक्तः स मे प्रियः यस्मन्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगे मुक्तो यः स च मे प्रियः अनपेक्षः शुचिदक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न रिष्यति रेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः
समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियः। ઓમ તત્સદિતિ. બંધ કરવું પડશે દાદી. ઓમ તત્સદિતિ. શ્રીમદ્ભગવદ્ગીતાસુ ઉપનિષત્સુ બ્રહ્મવિદ્યાયાં યોગશાસ્ત્રે શ્રીકૃષ્ણાર્જુન સંવાદે ભક્તિયોગ નામ દ્વાદશોऽધ્યાયः. હરે કૃષ્ણ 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 હરે હરે, હરે રામ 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 હરે હરે. अथ त्रयोदशोऽध्यायः ક્ષેત્રજ્ઞવિભાગયોગः. એનું સ્ક્રીન બંધ કરી દે રોઈને, એમાં ચાર્જ નથી થઈ રહ્યું એટલા માટે. મોબાઈલમાં પ્રકૃતિમ પુરુષમ ચૈવ ક્ષેત્રમ ક્ષેત્રજ્ઞમેવ ચ એતદ્વિદેતુ ઇચ્છામિ જ્ઞાનમ ચૈવ જ્ઞાનમ જ્ઞેયમ ચ કેશવ ઇદમ શરીરમ કૌન્તેય ક્ષેત્રમેત્યભિધીયતે એતદ્યો વેદ્ધિ तं રાહુ ક્ષેત્રજ્ઞ ઇતિ તદ્વિધિ. ક્ષેત્રજ્ઞં ચાપી તમામ વિદ્ધિ સર્વત્ર સર્વક્ષેત્રેષુ ભારત. ક્ષેત્રજ્ઞયોજ્ઞાજ્ઞા યત્ત જ્ઞાનામतं મમ તક્ષેત્રં યંચ યાદૃક્ય યદ્વિકારી યતશ્ચ યત સ ચ યો યત્પ્રભાવશ્ચ તત્સમાસેન મે શૃણુ. ઋષિર્ભિર્બહુધા ગીતમ છંદોભિર્વિવિધે પૃથક્ બ્રહ્મસૂત્રપદેશ્ચૈકં હેતુમદ્ભિવિનિશ્યતે. મયા ભૂત અહીંયા અવાજ નહીં પ્લીઝ. મયા ભૂતાહંકારો બુદ્ધિ અવ્યક્તમેવ હય ચ ઇન્દ્રિયાણિ દશેકં ચ પંચચેન્દ્રિયગોચરા ઈચ્છાદ્વેષ સુખમ દુઃખમ સંઘાતશ્ચેત ધૃતિઃ એતક્ષેત્ર સમાસેન સવિકારમુદારતમ. અમાનિત્વમ અદંભિત્વમ અહિંસા ક્ષાંતિરાર્જવમ આચર્યોપાસનમ શૌચમ સ્થિરમાસનમ નિગ્રહ ઇન્દ્રિયાર્થેષુ વૈરાગ્યમ અહંકાર એવ ચ જન્મ મૃત્યુ જરા વ્યાધિર્દુઃખ દોષાનુદર્શનમ અશક્તિર્નિસ્વંગ પુત્રદાર ગુહાદિષુ નિત્ય ચ સમચિત્તસ્ટમ અનિષ્ટો અપપત્તિષુ મયી ચાનન્યે યોગેન ભક્તિરવ્યભિચારિણી વિવિક્તદેશો સેવિત્વમ અમરતિર જન સંસદી અધ્યાત્મ જ્ઞાન નિત્યત્વમ તત્વજ્ઞાનાર્થ દર્શનમ એતજ્ઞાનેતિ પ્રોક્તમ અજ્ઞાનમ યદતોન્યથા જ્ઞેયં યત્ત પ્રવક્ષ્યામિ યજ્ઞાત્વામૃતમ મશ્નુતે. અનાદિમનંતરમ મત્પરમ બ્રહ્મ ન તત્ નાસદુચ્યતે સર્વત પ્રાણિપાદમ તत् સર્વતોક્ષિ શિરોમુખમ સર્વત ક્ષિતિમન્લોકે સર્વં વૃત્ય સમ આવૃત્ય તિષ્ઠતિ. સર્વેન્દ્રિય ગુણાભાસમ સર્વેન્દ્રિય વિવર્જિતમ અસક્તમ સર્વભૂતૈવ નિર્ગુણ ગુણભુક્ ભૃંક ચ બહિરંતશ્ચ ભૂતાનામ અચરમ ગોચરમેવ ચ સૂક્ષ્મતત્વા વિજ્ઞેયં દૂરસ્થમ ચાંતિકે ચ તત અવિભક્તમ ચ ભૂતેષુ વિભક્તમિવ ચ સ્થિરમ ભૂતભૃત ચ તજ્ઞેયં ગ્રસિષ્ણુ પ્રભવિષ્ણુ ચ જ્યોતિષામશ્નિ જ્યોતિષતમસ પરમુચ્યતે. જ્ઞાનમ જ્ઞેયં જ્ઞાનગમ્યં હૃદિ સર્વસ્ય તિષ્ઠિતમ
विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त इति द्वज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्ययनादि उभावपि विकारांश्च गुणाश्चैव विद्धि प्रकृति संभवान् कार्यकार्यं कर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजा गुणा कारणं गुणसङ्गस्य सदसत् योनिषु जायते उपद्रष्टानुमन्ता च भोक्ता भोक्ता महेश्वरं परमात्मेति चापि उक्तो देहेऽस्मिन् पुरुषः परः य एवं व्यति पुरुषं प्रकृतिं च गुणे सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वामे जानन्तः श्रुत्वान्येभ्य उपासते ते अपि चातितरन्तेव मृत्युश्रुतपरायणा यावत् सज्जायते किंचित सत्वं स्थावरजंगमं क्षेत्रं क्षेत्रसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठतं परमेश्वरं विनश्यन्तस् अविनश्यन्तं य पश्यति स पश्यति समं पश्यन् हि सर्वत्र समव्यवस्थितमीश्वरं न हि हीनस्यात्मनात्मानं ततो याति परां गतिं प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः य पश्यति तथात्मानं अकर्तारं स पश्यति यथा भूत पृथक् भावन् एकस्थम् अनुपस्थिष्यति पश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वा निर्गुणत्वात् मत्पर परमात्माम् अव्यय शरीरस्थितोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतः सौक्ष्म्याद् आकाशं नोपलिप्यते सर्वत्रान्वस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाश प्रत्येक कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्र क्षेत्रयो रेवन्मनन्तरं चानक चक्षुषा भूत प्रकृत मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ योग नाम 14 अध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे हरे अथ पंचदश अध्यायः चतुर्दश अध्यायः सॉरी तृतीयः तो पहले गुणत्रय विभाग योगः परं भूय प्रवक्ष्यामि नानानां ज्ञानमुत्तमं यज्ञात्वा मुनेः सर्वे परां सिद्धिमतो गताः इदं ज्ञानमुपाश्रित्य मम साधर्ममागता सर्गे अपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मान् गर्भमहा दधाम्यहं संभवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिर् अहं बीजप्रदः पिता तत् सत्वं राजस्वमम् इति गुणा प्रकृतिं सम्भवा निबध्नन्ति महाबाहो देहिन् अव्ययम् तत्र सत्वं निर्मलत्वम् प्रकाशकमनामयं सुखे संगेन बध्नाति ज्ञानसंगेन चानघ रजोरागात्मकं विद्धि तृष्णासंगं समुद्भवं तानि बध्नानि कौन्तेय कर्मसंगेन देहिनम् तमस्तं ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिर्निबध्नाति भारत सत्वं सुखे सञ्जयति रज कर्मणि भारत
ज्ञानमावृत्तं तु तम प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूयस्त्वं भवति भारत रजस्वमतमश्चैव तम सत्वं रजस्तथा सर्वदारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् वृद्धिं सर्वमित्युत इत्युत लोभः प्रवृत्तराभ्यस् लोभः प्रवृत्तिरारम्भ कर्मणामशम स्मृशा रजस्येतानि जायन्ते विवुद्धे भरतर्षभ अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् ततो तदोत्तमविदा लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मण सत्कृतस्याहुः सात्विक निर्मलं फलं रजस्तु फलं दुःखम् अज्ञानं तमस फलं सत्त्वं संजायते ज्ञानं रजसो लोभ एव स प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वगच्छन्ति सत्त्वस्सो मध्ये तिष्ठति राजसा जघन्यगुणान् वृत्तिस्था अधो गच्छन्ति तामसा नान्यगुणे लभ्य कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखं विमुक्तो मृष्यते श्नुते कलिंगे स्त्रीन् गुणानेता अतीतो भवति प्रभो किमाचर कथं तेषां स्त्रीगुणान् अतति वर्तते प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो अवतिष्ठति नेङ्गते समदुःखसुखस्वस्थ समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीर तुल्यनिन्दास्तुतिर् तुल्यनिन्दात्मसंस्तुति मानपमानयोस्तुल्य तुल्यो मित्रारिपक्षयो सर्वारंभ परित्यागी गुणातीत च उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्वा तेनान् ब्रह्मभूयान् कल्पते ब्रह्मणो हि प्रतिष्ठाह्यम् अमृतं व्यवसायस्य स्यास्य च शाश्वतस्य च धर्मस्य सुखे सेकान्तकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योग नाम चतुर्दशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चौर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नन्तो न चादि न च सम्प्रतिष्ठा अश्वत्थमेनं सुहृदमूलम् असङ्गच्छच्चेन दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे
निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञे गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूता सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्रामत्रीश्वर गृहीतेतानि संयाति वायुर्गन्धानि वाशत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानं नैनं पश्यन्त चेतसा यद्यादित्यगतं तेजो जगद्भासेतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणपानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदेश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदो एव चाहं त्वामिमो पुरुषो लोके क्षरचाक्षर एव च क्षर सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमपुरुषस्तन्य परमात्मेति उदाहृत यो लोकत्रयमाविश्य बिभर्तव्य ईश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तम अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तम यो मामेवम् असम्मूढो जानाति पुरुषोत्तम स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्त्वा मया नघ एतद्बुद्ध्वा बुद्धिमानः स्यात् कृतकृतश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तम योग नाम पंचदशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे अथ षोडशोऽध्यायः देवासुरसम्पद्विभागयोगः अभयं सत्त्वसंशुद्धिं ज्ञानयोगव्यवस्थितिः ज्ञानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्तत्याग शान्तिरपशनं दयाभूतेष्वलोलुप्त्वम् आर्दवं ह्यचापलं तेजक्षमा धृतिः शौचम् अद्रोहो नीतिमानिता भवन्ति सम्पदं देवी अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थं सम्पादमासुरीं देवीं सम्पाद्विमोक्षाय निबद्धायम् आसुरीमता मा शुच सम्पदं देवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् देव आसुरी एव च देवो विस्तरश प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तं च निवृत्तिं च जना न विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परं सम्भूतं किमन्त्यकामहेतुकम् एतां दृष्टिम् अष्टभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्त्य उग्रकर्माण क्षयाय जगतो हिता कामामिश्रत्य दुष्पुरं दम्भवान् मदान्वितः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रतः चिन्ताम् अपरिमेयां च प्रलयान्ता अमुपाश्रिता कामोपभोगा परमा एता विदितनिश्चिता आशापाशशतेर्बद्धा कामक्रोधपरायणा इहन्ते कामभोगार्थम् अन्येनार्थं संचयान् इदमाद्य मया लब्धिम् इमं प्राप्स्ये मनोरथम् इदमस्तिदमपि मे भविष्यन्ति पुनर्धनम् असौ मया हत
शत्रुन् अहनिष्ये चापन चापरानपि ईश्वरोऽहं योगी सिद्धोऽहं बलवान् सुखी आढ्यो जनवानास्मि कोऽन्योऽस्ति सदृशो मयं यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानम् अदान्वितः यजन्ते नाम यज्ञेस्ते दम्भेन अविधिपूर्वकम् अहङ्कारबलं दर्पं कामक्रोधं च संश्रिता मामात्मपरदेहेषु प्रद्विषन्तो भयसूयका तानहं द्विषत क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्त्रं शुभानाम् आसुरींश्चैव योनिषु आसुरीं योनिमापन्ना मूढाः जन्मनि जन्मनि मामप्याय कौन्तेय ततो यान्त्यधमाम् अधमां गतिं त्रिविधं नरकेस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस् तस्मादेत्यत्र त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारे स्त्रीभिर्नरः आचार्यत्यात्मानः श्रेयस्तो ततो याति परां गतिं यः शस्त्राविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रं विधानलोकं कर्म कर्तुमर्हसि। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे देवासुर संपद्विभाग योग नाम षोडशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। તમે શ્રદ્ધાતયા યોગ વાંચશો 17મો અધ્યાય તમે વાંચશો તમને કદાચ 17 પાછળના અધ્યાય તમને કદાચ સારા ફાવતા હશે. હું તમને આપું માઇક, અહીંયા આવી જાઓ. માઇકમાંથી બોલવું પડશે. તમે અહીંયા આવી જાઓ. 17મો અધ્યાય અહીંયા આવી જાઓ. અહીંયાથી ચાલુ. R1 એક question છે. R1, do you have a question? Join audio. Yes, Arwa, do you have a question? Okay, let me continue. स्टार्ट करो. सप्तदश अध्याय श्रद्धात्री विभाग योग. अर्जुन उवाच ये शास्त्रविधि मृत्सुजै यजन ये शास्त्रविधि मृत्सुजै यजन्ते श्रद्धान्विता तेषां निष्ठा का कृष्ण सत्वमाहो रजस्तम. श्री भगवान उवाच त्रिविधा भवति श्रद्धा देही नाश स्वभावजा
सात्वकी राजसी चैव तामसी चेतिता शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽहं पुरुष यो यच्छद्रस एव स यजन्ते सात्विका देवान् सरक्षासि राजता प्रेतान् भूतगणाश्चान्ये यजन्ते तामसाधना अशास्त्रभीतं घोरं तप्यन्ते ये तपोजना दम्भकार संयुक्ता कामरागबलान्विता कर्षयन्त शरीरस्थ भूतग्राममचेतस माचेवान्त शरीरस्थ तान्वितासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तततानां तेषा भेदामयं शृणु आयुष्वत्तकलारोग सुखप्रीतिविवर्धना रस्यास्तिग्नास्तिरादग्धा आहार सात्वकप्रिया कट्टवं न विम्नातिष्ण तिष्णवृक्षविदाहिना आहारराजसस्येष्टा दुःखशोकामया प्रता यात्यां गतिरत उति पर्योषिते चेत् उच्छिष्टमपि चामेद्य भोजन तामसपर्यम् अफलाघ्राविधि यज्ञो विधि द्रष्टव्य इच्यते यस्त्वमिति मनस समाधाय स सात्विक अभिसंधाय तु फलं दम्भार्थमभिदेवयत् युज्यते वर्षक्षेत्र यज्ञविधिराजसं विधिमिसृष्टं न मंत्रहीनमदक्षिणं श्रद्धाभिरहितं यज्ञ तामस परिचक्षते देवद्वित्पुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्म अहिंसा च शारीरतपुच्यते अनुद्वेगकरं सात्य सत्यप्रियति जयत स्वाध्यायाप्सनं वेगं वाङ्मय तप उच्यते मन प्रसाद सौम्यत्म मौनमात्मा विनिग्रह भाव संस्तुतिर्ये तपो मानसमुच्यते श्रद्धया पर्यातप्तं तपस्तंति नरे अफलांसिते सात्विक परिचक्षते सत्कारमान पूजार्थ तपोदम्भेन चेवयत् क्रियते तदिहं प्रोक्तं राजसं चलमं ध्रुवं मूढज्ञानहत्य यत्प्रियकाकृतप परस्यनार्थवा तत्तमासमुदाहृतं दातव्यमितिदेनान दीयतेनुपकारेणे ते देशे काले च पात्रे च तत्तानं सात्विकं श्रुतं यत्युप्रतुपकारता फलमुदेशे व्याघ्नं दीयते च परिक्लिष्ट तत्तानं साजसंस्कृतम् अदेशकाल यद्यानं पात्रे भयस दीयते असत्कृतान तत्दावृतम् ओम तत्तिति निर्देशो ब्रह्मण सिद्धि स्मृत ब्रह्मणस्तेन वेताय यज्ञ साविता पुरा तस्माद्दात्य यज्ञ दान तपक्रिया प्रभवन्ते विधानोक्ता सततं ब्रह्मवादिनं तदित्यनभिसन्धाय फल यज्ञ तपक्रिया दानक्रियविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदिते प्रयुज्यते प्रशस्ते कर्मणि तथा सतप्त पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः चोच्यते कर्म चैव ततीर्यस्य सदित्वा विद्यते अश्रद्धाहुत तपस्तं कृत च एत असदिति च पार्थ न तुरत ओम तत्तदिति श्रीमद्सुपनिषत्सु ब्रह्मविद्यायोगशास्त्रे कंसवते सतनामय हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अथ 10th मोक्ष संन्यास योग। अर्जुन उवाच संन्यास्यस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथुकेनेश निषूदन। श्री भगवान उवाच काम्यना कर्मणान्यास संन्यास कवयो विदु सर्वकर्मफलस्त्यागं प्राहुस्त्याग विचक्षणम्। त्याज्य दोषोदिक्यय कर्म प्राहु मनीषिणं यज्ञदान कर्मण्य त्याजमिति चापरे निश्चय शृणु मे तत्र त्यागे भरत सत्तमं त्यागो हि पुरुषव्याघ्र देवी संपर्कित यज्ञदान कर्मण्य त्याज्य कामय तथा यज्ञोदान तपश्चैव पवनानि मनीषिणां
एतान्यपि कर्माणि संज्ञेयफलानि च कर्तव्यनिति विपार्थ निश्चितमतमुत्तमम् नियतस्य तु संन्यास कर्मणो पद्धते मोह तस्य परित्याग तामस परिकीर्तिते। दुःखमित्येवत् कर्म काय कलेशभया त्यजेत् सकृतराज त्याग नैव त्याग फलभेत कार्यमित्येवत् कर्म नियते कर्जुनं संज्ञ त्यक्त्वा फलस्तेव त्यागतिमुक्ते न द्रेष्ट कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी चेन सन्नयं न हि देहप्रदशक्य त्यक्तु कर्माण शेषत यस्तु कर्मफलत्यागी स त्यागी दीयते अनिष्टमिष्ट च त्रिविध कर्मफलं भवत्यातज्ञाप्यत्य न च ज्ञाकृत पच्चैतानि महाबाहो कारणानि निबोध मे सांघ्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठान तथा कर्ता कर्ण च पृथग्वेदितं विविधाश्च पृथक्चेष्ट दैव चैवात्र पंचमं शरीरवान्मयवित कर्म प्रारब्धेत नरम् न्यायव्याप्य पच्येते तत्रैव क्षति कर्तारम् आत्मान न केवल हेतुयम् पश्यन्त कृत्तिबन्ना स पच्यते दुर्गति यस्य नाकृतो भावो बुद्धिः स न लिप्यते हत्वा विषा इमं लोकान् हति न निबध्यते। ज्ञान ज्ञान परिदाता त्रिविध कर्म चोदना कर्ण कर्म करते थे त्रिविध कर्म संग्रह ज्ञान कर्म च कर्ता च त्रिवगुण भेदत प्रोच्यते गुण संज्ञाने यथावचुनितान्यपि सर्वभूतेषु इनकं भवमीक्षते अविभक्त विभक्तेषु तज ज्ञान विधि सात्विकं पृथक् तद यज्ञानं नाना भावा पृथक विधान वेति सर्वेषु भूतेषु तजत् ज्ञान विधि राजसं यत्युक्तं कर्मे कार्य सक्तमे हुतम अतद्वार्थजल्पच्च तत्तमसंवृतम नियत संगरित अरागकृतम अफल पेप्सुना कर्म यत सात्विकमुच्यते यत्युक्कां पेप्सुना कर्म साह कारेण वाप्यनम क्रियते बहुलायास तदर्भृतम अनुबंधक्ष हिंसान मनवेक्ष च पुरुषम मोहदर्भित कर्म यत नामुसमुच्यते मुक्तो संगनहंवादी धृत्यु साम समन्वित सिद्ध सिद्ध निरकार कर्ता सात्विक उच्यते रागी कर्मफल अपसेसु लुब्धो चिंतात्मको शुचि हर्ष सुखान्वित कर्ता राजा सपरिकीर्तित अयुक्त प्राक्त शब्द सठोर निष्कृति कोल्लिस विषादी दुर्गुसुत्री च कर्ता तामस उच्यते। बुद्धे भेदुतश्चैव पुनस्तविदित शृणु प्रोच्य मानसेषण पृथक्त्वेन धनंजय प्रवृत्ति च निवृत्ति च कार्य कार्य भया भये बंध मोक्ष च या वेत्ति बुद्धि सापात सात्विकी यया धर्मम धर्मम च कार्य च कार्यमेव च अयत्प्ररस बुद्धि सापाति राजसी अधर्म धर्मेति व्यापते मन्यते तामसावृता सर्वान्धविताश्च बुद्धि सापार्थ तामसी धृत्य ये धारते मन प्राणदीय क्रिय योगिन वचना तुझे सापार्थ सात्विकी यया दुधम कामर्थ धृत धार्यते चुनम प्रसंगिन फलाकांक्षी स्तुति सापार्थ राजसी यया स्वप्न भयम शोकम विषाद मदमेव स नविमुचि दुर्गधा स्तुति सापार्थ सामति सुख तेजानि त्रिविधम शृणु मे भरतसभ अभ्यास यत्र दुःखांत निगच्छति यदग्ने विषमिव परिणामे पुरुतपमं तथुक सात्विक पृतम विदयजनम विषन्द्रिय संग तद्ग्रदिमृतपमं परिणापे विषमिव तथुक राजसंस्मृतम यदग्ने चानुबंधे च सुह मोहनमात्मनं निद्रातलस्य प्रमादोत्त तत्तमतापुरुतम न तदस्ति पृथिव्या वा दिव्ये देवेषु व्यापुनं सत्त प्रकृतिर्मुक्त यद्यपि साते गुणगे ब्रह्मण स्थितियाभिषा शूद्राणांच परन्तप कर्माणि प्रविभक्तानि स्वभावगुणे समोदमस्तप शोच क्षान्तिराजरमेव च ज्ञान विज्ञानमास्तिक्यं ब्रह्म कर्म समाजिनां सौरतेजोदुतिताश्च युद्धे चाप्य पलायनं दानविस्वभावस क्षात्र कर्म स्वभावजं कृषि गौरस्य वाणिज्य वैश्य कर्म स्वभावजं परिचर्यात्मकं कर्म शुद्धसापि स्वभावजम्।
स्वे स्वे कर्मणभिरितर संश्रुति लभते नर सकर्मण्यत बुद्धि तथा विञ्जते तच्छृण यथा प्रवृत्तिभूताना येन सर्वमिदं ततं स्वकर्मणा च सिद्धिविदति मानं श्रियां सिद्धिर्विघ्न परधर्मानुतिष्ठते स्वभावनितकर्म कर्मधातुकिलबसं सहज कर्म कौन्तेय सदोस्मपि न तज्यते सर्वारंभा हि दोषेण तुमिरावृता असक्त बुद्धि सर्वतः असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृह नैश्च कर्म सिद्धि परमा संन्यासिनादि गच्छति सिद्धि प्राप्त तथा ब्रह्म तथा नाप्नो निबोध में समासेन व कौन्तेय निष्ठा ज्ञान से या परा बुद्धया विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दानि विसक्ता त्यक्ता रागदेशस्य वियुक्त सेवी लध्वासी यत वाक्याय मानस ध्यान यगोपरो नित्य वैराग्य समुपाश्रित अहंकारं बलं दर्पं काम क्रोध परिक्रियम् विमुच्य निर्मम शांतरो ब्रह्म भूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्ति लभते पराम भक्ता मां विजानान्ति यावन्तः सर्वे तत्त्वतः ततो मा त्वततो विसन्ति तदुरन्तरं सर्वार्कर्मणपि सदा कुर्वाणो मदव्याप्सृता मत्प्रतप्ति शाश्वतपदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परा बुद्धियोगमुपाश्रित्य मच्चित्त सततं भ्रम मच्चित्त सर्वदुर्गाणि मत्प्रतदस्यसि अथ चेत्त्वं महत्प्राणं सुरक्षसे विनश्यसि यदहंकारमाश्रित्य नो योत्स्य इति मन्यसे मिथ्ये व्यवस्थे प्रकृतिस्वाति नियुक्षति स्वभावजन कौन्तेय निबंधनस्वेन कर्मणा कर्तुर्नेच्छसि कौन्तेय करिष्यति तथा ईश्वर सर्वभूतानां हृदय सुजनस्तिष्ठति ब्रह्म सर्वभूतानि यन्त्ररूढानि मायता तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् शान्ति स्थानं प्राप्स्यते शाश्वतम् इति ते ज्ञानमख्याता गुह्यादुतर मया विमुषेदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतनं भूय शृणु मे परमं वच इष्टोऽस्मि दृढमिति ततो यक्ष्यामि ते हितं मन्मना मद्भक्तो मद्याजीमा नमस्कुरु मामे स्वेष्यसि सत्यं ते प्रतिजाने निपश्यसि मे सर्वधर्मापदेशस्य मामेक शरणं व्रज अहत्वा सर्वपापेभ्यो मोक्षयिष्यामि आशु च इदं ते नात्पस्काय न भक्ता कदाचन नाचा सुसुष्टुवाच्यन्न न च मादयोदेश्यं य इं परमगृह्य मद्भक्तिविधियास्यति भक्तिमयि पराकृत्व मामे व्यस्यत संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृतं भवितानि च मे तस्य धन्यप्रियतरो भवि अद्यश्च इमयो धर्मसंवादमावयो ज्ञानयज्ञेनामिष्ट स्यामिति मे मति श्रद्धा नश्यसे शृणुयादपि यो नर सोऽपि मुक्तशुभान् लोकान् प्राप्ते पुण्यकर्मणां कच्चिदेत च पार्थ त्यगेन चेतसा कतिज्ञानसम्मोहं प्रणश्यस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रदनाच्युत चितोत्मिकथकन्देह करिष्ये वचनं तव संजय उवाच इत्यह वासुदेवस्य पार्थशतमहात्मनं
संवादमिमं श्रुतस्य उद्धतरोमहर्षणं व्यासप्रसादतत्तुना तथा गृहं परं योगयोगेश्वर कृष्ण साक्षात्कते स्वयं राजा संस्मृत्य संवादमिवद्भुतं केशव अर्जुनं पुण्य ऋष्यामि जमुरसे तच्च संस्मृत रूपबुद्धते हरे विस्मय महान जन्म ऋषस्माचीज पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धनं तत्र श्री विजयभृद प्रीतिमितिमकम् ओम तत्तदिति श्रीमद्विष्णुसु ब्रह्म विद्या योग शास्त्रे श्रीकृष्ण संवादे मुगसनामुदाय हरे कृष्ण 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 हरे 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 राम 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 हरे। बरोबर प्रकाश भाई So, Hare Krishna, dear all. Thank you everyone for joining today's Bhagavad Gita session. And I would like to show you here all our elders are sitting here and they are listening. So it is a aged care home, and me and Rohin, we are staying at with them because my mother is here. So my mother is in some other room. She can't walk, so isn't here. But I'm very much feeling blessed today that that I could get opportunity to recite the shlokas in front of these people, and also give few of them the opportunity to read. And thank you so much, Khyati Mataji. And his name is Prakash Bhai. He is very expert in reciting. So last 2 chapters is all glories to him. Thank you so much everyone for joining. Hare Krishna, and may Krishna bless us. We always live in the lotus feet of Srila Prabhupada and Lord Shri Krishna, just like Hari Bol, just like Arjuna got the shelter from Lord Shri Krishna on the same day. May we also get sympathy, like shelter at lotus feet of Krishna. Thank you so much. Hare Krishna. Hari Hari Bol. Thank you, Mataji. Hare Krishna. Thank you. And I would also like to thank Rohin Jani, my son Rohin, who is displaying the slides, and everyone for joining, taking your time out and giving it to Krishna and Arjuna. Thank you so much. Hare Krishna. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. Hare Krishna. Yes. Thank you, Hare Krishna, Prabhu. Hare Krishna.